यान् ये च ये च कठिनग्रन्थमपि सरलरीत्या स्पष्ट मधुररूपेण च पाठयन्ति येन सर्वेषां जिज्ञासूनाम् अनायासेन सुबोधो भवति तादृशायि आचार्याः एतेव आचार्येभ्यः सङ्गोष्ठ्याः पक्षतः हार्दं हार्दं स्वागतं प्रकटीकरोमि एवमेव अस्यां सङ्गोष्ठ्यां समुपस्थिताः सन्ति भागवृत्यारः आचार्याः प्राध्यापकाः प्राध्यापिकाः सदछात्राश्च ज्ञान अमृतपानार्थं सर्वे समागताः सन्ति एतेषां सर्वेषां सर्वासां च कृते हार्दं हार्दं स्वागतं वितनोमि सम्प्रति अहं सम्प्रार्थयामि यत् अस्य दिवसस्य ज्ञानामृतपानं कारयन्तु इति आचार्याः रामकिशोर त्रिपाठी वर्याः। येनैरितः प्रवर्तन्ते प्रायिणः स्वेषु कर्मसु तं वन्दे परमात्मानं स्वात्मानं सर्वदेहिनाम्। नमो नवघनश्याम कामकामितदेहिने कमलाकामसौदाम कर्णकामितदेहिने ग्रन्थग्रन्थिविदारणेति निपुणः प्रज्ञावतां पारधिः यस्याध्यापनगौरवायेन बटवः शास्त्रार्थपारङ्गताः संकल्पेन तनोति लोकविभवं शिष्यानुकूलं सदः तं श्री पार्थनाथ नाम विदितं वन्दे दिव्यदारुणम्। अयमान्याः प्रतिभागिनः अद्य सुखी ग्रंथस्य सिद्धांत पक्षे यद् लक्षणमस्ति तद् लक्षणस्वरूपः स्वरूप विचारः क्रियते। इतः पूर्वम् एकादश लक्षणानि प्रकल्पितानि तेषु लक्षणेषु च प्रतिबाधिभिः दोषः प्रदत्तः। अतः लक्षणं किमपि स्वप्रकाशस्य किमपि लक्षणं न भवति। येन लक्षणेन स्वप्रकाशं लक्षितं स्यात् तद् स्वप्रकाश लक्ष्यं न भविष्यति इति पूर्वादीनाम् आशयः। तदुच्यते लक्षणं स्वप्रकाशस्य लक्षणम् असम्भवं नास्ति, स्वप्रकाशस्य लक्षणं संभवति। किं तत् स्वप्रकाशस्य लक्षणम्? अत्र कारिकानुबद्धं स्वप्रकाश लक्षणम् अपरोक्ष व्यवहतेः योग्यस्य अधिपदस्य नः संभवे स्वप्रकाशस्य लक्षणा संभवा कुतः। अत्र अपरोक्ष व्यवहतिः बी अपूर्वक ही धातोः भावे घञ प्रत्यय सति व्यवहारः इति शब्दः संपद्यते। तस्मिन्नेव अर्थे बी अवो पूर्वक हे धातोः भावे अक्तिं प्रत्यय सति व्यवहतिः इति शब्दस्य निष्पत्तिर्भवति। व्यवहति व्यवहारयोः समानार्थकत्वम्। अत्र व्यवहार अर्थे व्यवहति पदस्य प्रयोगः। अपरोक्षाचासो व्यवहतिः अपरोक्ष व्यवहतिः तस्याः योग्यस्य अपरोक्ष व्यवहार व्यवहति योग्यस्य एतस्यैवमर्थः अपरोक्ष व्यवहार योग्य। अपरम अधिपदस्य पद्यते बोध्यते इति
पदम अर्थः विषयः। पद परम पद पदम अत्र पद पदम विषय परम। विषय अर्थ से बोधकाः पदम न तो शब्द अर्थ से बोधकाः। धी पदम ज्ञान पदम धिया पदम धी पदम इति अस्य अर्थः ज्ञान विषयः वेद्यः। धियः पद पदस्य विषयः अर्थः धी पदस्य ज्ञानम् अर्थः। अतः धियः पदम धी पदम इति ज्ञान विषयो अर्थः वेद्यो अर्थः। न धी पदम अधिपदम इत्यस्य अर्थः अवेद्यमिति। तस्य अधिपदस्य विशेषणकोटो प्रवेश्य अधिपदस्य अपरोक्ष व्यवहार योग्यस्य स्वप्रकाशस्य संभव। अर्थात स्वप्रकाशस्य लक्षणम अपरोक्ष अवेद्यत्वम अपरोक्ष व्यवहार योग्यत्वम। एतेन अवेद्यत्व विशिष्ट परोक्ष व्यवहार योग्यत्वम एतद लक्षणम स्वप्रकाशस्य संभवते। अतः कथम प्रतिपाद्यते स्वप्रकाशस्य लक्षण न संभवते। अपरोक्ष व्यवहते योग्यस्य अपरोक्ष व्यवहार योग्यस्य अधिपदस्य अवेद्यस्य स्वप्रकाशस्य संभवे लक्षणे। लक्षण संभव कुतः लक्षण से संभव लक्षण संभव लक्षण संभव कस्मात् भवति प्रतिपाद्यते एतत्तु लक्षणं संभवत्येव अवेद्यत्वे सति अपरोक्ष व्यवहार। अस्याः कारिकायाः व्याख्यानं तैः आचार्यैः क्रियते। न तावत् स्वयं स्वप्रकाशे लक्षण संभवः। स्वयं स्वप्रकाश पदार्थे स्वयं स्वप्रकाश लक्ष्य या स्वयं स्वप्रकाश विषये लक्षणमेव न संभवति यो हि भवतामाशयः आसीत्। यतस्य भवद्भिः प्रकल्पितानि नैकविधानि लक्षणानि तेषु लक्षणेषु भवद्भिः स्वयमेव अतिव्याप्ति अव्याप्ति संभवादि दोषाः प्रदत्ताः इति कृत्यैव भवद्भिः मन्यते लक्षणं न संभवति। संभवति लक्षणं स्वप्रकाशस्य लक्षणः संभवः कथं न इति अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यतायाः लक्षणत्वात्। योग्यत्वं योग्यता वा तल प्रत्ययः स्वप्रत्ययस्य भावार्थे भवति। अतः अपरोक्ष व्यवहार योग्यत्वं यद्वा अपरोक्ष व्यवहार योग्यता अनयोः पदयोः एकः एव अर्थः। अतः लक्षणं स्वयं स्वप्रकाशस्य लक्षणम् अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वं तदलक्षणत्वात् तस्य लक्षण तदलक्षणं तस्य स्वयं स्वप्रकाशस्य लक्ष्यत्वात् लक्षणम् अस्ति। अतः स्वयं स्वप्रकाशे लक्षण संभवः इति न भवद्भिः वक्तव्यम्। यतस्य अत्र भवद्भिः प्रतिभागिभिः
ध्येयम् अपरोक्ष व्यवहार योग्यत्वे सति अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वम् इति लक्षणमपि एकादश एकादशतमे एकादशतमम् इदमेव लक्षणं तत्र उपस्थाय तत्र दोषाः प्रदत्ताः। तत्र के दोषाः प्रदत्ताः? ये दोषाः अस्मिन् निर्दुष्टे लक्षणे दोषावुद्भाविताः पूर्वपक्षिणा ते दोषाः निराकरणीयाः। न च योग्यता लक्षण धर्मांगीकारे तस्य अपरोक्ष व्यवहार योग्यत्वे सते अपरोक्ष व्यवहार योग्यत्वे सते यद्वा अवेद्यत्वम् अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वम्। तत्र यदि अपरोक्ष व्यवहार योग्यता धर्मः लक्षणे अंगीक्रियते तदा तत्रैव उक्तं मोक्ष दशायां आत्मने कश्चित् धर्मो न भवते। आत्मा तो स्वयं स्वप्रकाश भूता चिद्रूपा परंतु तस्मिन् आत्मनि मोक्ष दशायां कश्चिदपि धर्मः न वर्तते न तिष्ठति। अतः यदि कश्चिदपि धर्मः तत्र नास्ति तदा योग्यता लक्षण योग्यता यो लक्षण से धर्मः अपरो अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यता इति योग्यता रूप योग्यता यह लक्षण धर्म सापि धर्म तत्र न भविष्यति निर्धर्मकत्वादात्मनः। अतः मोक्ष दशायां प्रलये च अव्याप्ति प्रदत्ता। यतस्य मोक्ष दशाया मोक्ष काले आत्मा निर्धर्मकः अद्वितीय आत्मा निर्धर्मकः निर्गुण आत्मा तत्र स्वप्रकाशस्य लक्षणं न गच्छति। स्वप्रकाशस्य लक्षणस्य समन्वयो तत्र न भविष्यति। यतस्य तत्र आत्मा निर्धर्मः लक्षणं च योग्यता धर्म घटितं लक्षणं तत्र कश्चिदपि धर्म यदि नास्ति तदा अपरोक्ष व्यवहार योग्यता धर्मोऽपि नास्ति। अव्याप्ति अथ च अद्वैतिनान्नये आत्मने केचनपि धर्माः न सन्ति। आत्मा सर्वथा सर्वदा निर्धर्मकः अवत्र च अपरोक्ष योग्यता रूपः धर्मः स्वीक्रियते। अतः अपसिद्धान्तः अयं भवतां सिद्धान्तः एव नास्ति यत् आत्मा सधर्मकः स्यात्। परञ्च यदि तादृश आत्मनः लक्षणं स्वप्रकाशभूतस्य आत्मनः यदि एतादृशं लक्षणं स्यात् तदा भवताम् अपसिद्धान्तः इति दोषद्वयं पूर्वं प्रदत्तम्। तौ दोषौ निराक्रियेते इति न शङ्कनीयम्। भवद्भिः अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्व रूपे लक्षणे
यदा संकितम मोक्ष दशायां लक्षणस्य अव्याप्ति अथ च अपसिद्धान्तः तद न संकनीयम् एतद् विषये शंका न करनी। कथमिति चेत् शंका कथं न करणीया। अत्रोच्यते अपरोक्ष व्यवहार योग्यता। का नाम अपरोक्ष व्यवहार योग्यता? यम याम योग्यताम धर्मत्वेन अभिमन्यमानः प्रतिवादे लक्षणे दोषम अक्षिपति। प्रतिवादिस्तु धर्मादाय दोषः प्रदीयते न तो तथा अपितु योग्यत्वात्तन्ताभावानधिकरणत्वं तदेव योग्यतात्वम्। नाधिकरणम् अनधिकरणमिति अधिकरणत्वात्तन्ताभावः अधिकरणात्तन्ताभावः इति अभावत्वेन सा योग्यता गृहीता। तथा सति योग्यत्वा अपरोक्ष व्यवहार योग्यत्वा त्यंता भाव अनधिकरणत्वम् एतदेव अपरोक्ष व्यवहार योग्यता। एतेन किम् आयातम्? यदि आत्मनि अपरोक्ष व्यवहार योग्यता कस्मिंश्चिदपि काले स्यात् भवेत् तदा सा आत्मा योग्यत्वात्तन्ताभाव अधिकरणं न स्यात्। यदि कस्मिंश्चित् यतस्य अत्यन्ताभावाधिकरणम् उच्यते। अत्यन्ताभावः त्रैकालिको भावः। यदि कस्मिंश्चिदपि काले अपरोक्ष व्यवहार योग्यता आत्मने वर्तेत तदा आत्मा अपरोक्ष व्यवहार योग्यतायाः योग्यता प्रतियोगिक अभावस्य अधिकरणं नास्ति। यत्र कदापि ये मोनो देखना है क्यों अक्षर आ रहा है। यदि कदाचिदपि यत्र कदाचिदपि अपरोक्ष व्यवहार योग्यता नास्ति यस्मिन् पदार्थे कदाचिदपि अपरोक्ष व्यवहार योग्यता नास्ति स पदार्थः एव अपरोक्ष व्यवहार योग्यता प्रतियोगी कत्यन्ता भाव अधिकरणम् यथा धर्माधर्मादि यद्वा एकेचन परमाणुआदयः वा इंद्रियादयः वा एकत्र कुत्रापि अपरोक्ष व्यवहार योग्या न सन्ति तत्र अपरोक्ष व्यवहार योग्यतायाः अत्यन्ताभावः ते च अत्यन्ताभावाधिकरणानि आत्मनित्य अपरोक्ष व्यवहार योग्यता व्यवहार काले स्वीक्रियते समाधि। अतः अपरोक्ष व्यवहार योग्यत्वा तन अयोग्यत्वा चिंता
भाव अधिकरणम आत्मा नास्ति। स्वप्रकाश स्वयं स्वप्रकाश भूत आत्मा नास्ति। अतः अपरोक्ष व्यवहार योग्यत्वात्यंता भाव अनधिकरणमेव अपरोक्ष व्यवहार योग्यता। एवमेव हे मनु लाड एवमेव भवद्भिरपि स्वीकर्तव्यम्। यतस्य भवतां मते द्रव्यस्य लक्षणं क्रियते, गुणवत्वं द्रव्यस्य लक्षणं, गुणवत्वं द्रव्यस्य लक्षणं यदि स्वीक्रियते तदा उत्पत्ति कालावच्छिन्नानि द्रव्याणि निर्गुणानि निष्क्रियानि च तिष्ठन्ते। अतः उत्पत्ति कालावच्छिन्ने द्रव्ये गुणवत्वं नास्ति। अतः अव्याप्ति। गुणवत्वं द्रव्यस्य लक्षणं यदि क्रियते तदा भवतां मतेपि इयम् अव्याप्ति संभवितुमर्हति। यतस्य क्षणं ग्रम उत्पन्नं द्रव्यं क्षणं निर्गुणं निष्क्रियं च तिष्ठति। तत्क्षणावच्छिन्न द्रव्ये गुणाः न सन्ति। अतः गुणवत्वं लक्षणम् उत्पत्ति क्षणावच्छिन्ने द्रव्ये नास्ति। अतः व्याप्तिः। अतः भवद्भिरपि गुणवत्वस्य लक्षणं कर्तव्यं। किं नाम गुणवत्वं? यद् द्रव्यस्य लक्षणं गुणवत्वं तद् कीदृशं गुणवत्वं? गुणवत्वात्यन्ता भाव अनधिकरणत्वमेव द्रव्यस्य लक्षणं। तत्र यत्र गुणवत्वं गुणाः सन्ति यस्मिन् तद् गुणवान्। गुणवतः भावः गुणवत्वं गुणत्वपदेन गुणाः इति। यतस्य मतु प्रत्ययः गुणवान् इति मतु प्रत्ययः गुणाशयस्य बोधकः गुणवत् पदार्थ भावे सति तत् गुणवत् प्रकारीभूतस्य धर्मस्य स्वपदार्थः भाव पदार्थः बोधको भाव प्रत्ययः बोधको भवति। अतः गुणवत्वं नाम गुणः। अतः गुणवत्वं द्रव्यस्य लक्षणं यदि स्वीक्रियते तदा गुणवत्वं नाम गुणः उत्पत्ति कालावच्छिन्ने द्रव्ये नास्ति। यदि च गुणवत्वात्यन्ता भावानधिकरणत्वमेव गुणत्वं स्वीक्रियते तदा गुणवत्वात्यन्ता भावः माने अर्थात गुणात्यन्ता भावः। गुणात्यन्ता भावः त्रैकालिकः भावः स च त्रैकालिकः भावः द्रव्येषु नास्ति। यतस्य उत्पत्ति क्षणावच्छिन्न द्रव्यातिरिक्त द्रव्येषु तो गुणाः वर्तन्तेव। अतः गुणवत्वात्यन्ता भावः क्व वर्तते? गुणेषु कर्मसु सामान्य अन्येषु द्रव्यातिरिक्त पदार्थेषु सर्वत्रापि गुणवत्वात्यन्ता भावः वर्तते। अतः ते पदार्थाः द्रव्यातिरिक्ताः पदार्थाः गुणवत्वात्यन्ता भाव अधिकरणानि। यतस्य
उत्पत्ति क्षणावच्छ द्रव्या उत्पत्ति क्षणावच्छे उत्पत्ति क्षण भिन्न क्षणावच्छिन्न द्रव्ये गुणाः वर्तन्ते अतः गुणवत्वात्यन्ता भाव अनधिकरणत्वम् एव द्रव्यत्वम् द्रव्यत्व द्रव्यत्वम् इति द्रव्यस्य लक्षणं भवद्भिः स्वीकृतः। अतः यो हि धर्ममादाय योग्यता धर्ममादाय प्रथमः दोषः व्याप्ति दोषः प्रदत्तः स च दोषः नास्ति यतस्य योग्यता नाम योग्यत्वात्यन्ता भावनधिकरणत्वं यो योग्यतात्वं योग्यत्वं वा अपरस्यापि सिद्धान्तः प्रदत्तः यतस्य योग्यता धर्मत्वेन न स्वीक्रियते अपसिद्धान्तः यदि योग्यता धर्म लक्षण घटितमेव लक्ष्यमस्ति तदा अपसिद्धान्तः प्रदत्तः तदुच्यते नापसिद्धान्तः। कथं नापसिद्धान्तः किं भवद्भिः आत्मनि धर्माः स्वीक्रियन्ते भवद्भिः आत्मनि धर्माः आम् स्वीकुर्मः आत्मनि धर्माः काल्पनिक धर्माणां संसार दशायाम् अस्माभिः आत्मायाम् अभ्युगमः अस्माभिः अभ्युगम्यते स्वीक्रियते काल्पनिक धर्माः आत्मनि संसार दशायाम् अतः संसार दशायाम् आत्मनि धर्माः कल्पिता धर्माः अस्माभिः स्वीक्रियन्ते अतः अपसिद्धान्तापत्ति दोषः यो हि द्वितीयो दोषः प्रदत्तः सापि दोषः न संभवति यतस्य आत्मनि काल्पनिकाः धर्माः अस्माकं नये अभिमताः सन्ति। तत्र उक्तम् अत्र अहमेव न वच्मि अपितु अत्र अस्माकं ये सिद्धान्ते प्रमिताः आचार्याः येषां प्रामाण्यम् अस्माकं येषां वचसां प्रामाण्यम् अस्माकं सिद्धान्ते उपगृहीतं ते आचार्याः एवं वदति स्म तेव वदन्ति स्म सन्ति धर्माः तत्र सुरेश्वराचार्यः साक्षात् द्वितीयोचार्यः प्रथमोचार्यः यदि शंकराचार्यः तेषामेव शिष्यः सुरेश्वराचार्यः ते एव प्रतिपादयन्ते अक्षमा भवतः केयं साधकत्व प्रकल्पने किन्न पश्यसि संसारं तत्रैव अज्ञान कल्पितम्। तत्र अक्षमा भवता केयं साधकत्व प्रकल्पने आत्मनस्य आत्मनि साधकत्व धर्मः अस्ति कश्चित् यदि आत्मा सर्वसाधकः तत्र अधिष्ठानत्वेन सर्वेषां वस्तूनां साधकः अतः तत्र साधकत्व प्रकल्पने साधकत्व धर्म प्रकल्पने अक्षमा भवता का कथम अक्षमन्ते भवन्ताः कथम क्षमाया भावाक्षमा इति अक्षमा कथम साधकत्व प्रकल्पने अस्ति किं संसारं तत्रैव
आत्मन्येव अज्ञान कल्पितम संसारिम किम न पश्यसि। यत्र आत्मनि अज्ञान कल्पितम सर्वमपि जगत अस्ति तत्र यदि कश्चित् योग्यता रूपः कल्पितः धर्मः स्वीक्रियेत तदा का सिद्धांत हानि न काचित् सिद्धांत हानि। अस्माकं सिद्धांते तो आत्मा अधिष्ठान भूतम। अधिष्ठान भूते आत्मनि समेपि पदार्थाः अध्यस्ताः समेपि धर्माः काल्पनिका अध्यस्ताः। अतः आध्यस्य अपारमार्थिक आतात्विक धर्मवान आत्मा अस्ति। आत्मातिरिक्तः कश्चित् तात्विकः धर्मः नास्ति इति। आत्मा एव तात्विकः। यदि आत्मातिरिक्तः कश्चित् तात्विकः धर्मः तद्धर्मवान् आत्मा स्वीक्रियेत तदैव अपसिद्धान्तः। यतस्य निर्धर्मकत्वं नाम आत्मसजातीय धर्माभावत्वम्। आत्मसजाति धर्माभावत्वमेव निर्धर्मकत्वम्। आत्मसजातीयः कश्चित् धर्मः आत्मनि नास्ति तत्प्रतियोगिकः भावः एव आत्मनि अस्ति। अतः आत्मा निर्धर्मकः। ये काल्पनिकाः धर्माः ते आत्म समसत्ताकाः न संभवन्ति। आत्मा तो त्रैकालिकबाध्यः परमार्थिकः। परमार्थिकः यदि धर्मः स्वीक्रियेत तदैव सधर्मकत्वं सगुणत्वं वा अपसिद्धान्तः पाद्येत। अतः सुरेश्वराचार्य वचनम एवंच सुरेश्वराचार्य वचनमेव नहीं अपितु द्वितीय भगवत शंकराचार्य पादानां शिष्यः पद्मपादाचार्यः। पद्मपादाचार्येणापि स्वकीये ग्रंथे पंचपादिकायाम् उक्तम् आनंदो विषयानुभवः नित्यत्वं चेति सन्ति धर्माः आत्मनः इति। आत्मनः आनंदो धर्मः। आत्मनो विषयानुभवो आनंदो धर्मः नित्यत्वं धर्मः अथवा आनंदः विषयानुभवः नित्यत्वम् आनंद रूपत्वं ज्ञातृ रूपत्वं अनित्यत्वं च धर्म आत्मनि सन्ति। अतः एते धर्मत्वेन कल्पिता हे धर्माः ते परमार्थिकत्वेन न सन्ति। तत्र आनंद स्वरूपे आत्मनि आनंदत्वं धर्मः तत्र विज्ञाति स्वरूपे आत्मनि विज्ञातित्वं धर्मः तत्र नित्ये आत्मनि नित्यत्वं धर्मः। कथं धर्मः इति तत्र अग्रे उच्यते। नित्यत्वं नाम त्रिकालाबाध्यत्वम् एवं नित्यत्वं विभुत्वं नाम देशापरिच्छिन्नत्वम्। अतः अभावत्वेन अभावाधिकरणत्वेन भावत्वेन धर्माः अत्र स्वीकर्तुं शक्यते। अत्र आनंदो नाम दुःखाभावः विषयानुभवो नाम विषयानुभवो अत्यन्ताभावः नित्यत्वं नाम
उत्पत्ति विनाश उत्पत्ति विनाशा भावः नित्यत्वम् अतः एतादृशः धर्माः कथितुं शक्यते। अतः मोक्ष दशायां विवक्षित धर्माभावेपि कदाचित् सत्त्वेन तदत्यन्ताभावाधिकरणत्वस्य गुणाशयो द्रव्यत्वमुत्सिद्धेः। अतः मोक्ष दशायां विवक्षितः धर्मः अपरोक्ष व्यवहार योग्यता रूपः धर्मः साधु धर्मः मोक्ष दशायाम् आत्मनि नास्ति, परंतु कदाचित् सत्त्वेन यदि अपरोक्ष व्यवहार योग्यता रूपः धर्मः संसार दशायाम् अस्ति कदाचित् सत्त्वेन तदत्यन्ताभावः विवक्षित धर्मस्य अपरोक्ष व्यवहार योग्यता धर्मस्य अत्यन्ताभाव अधिकरणम आत्मा न संभवति अनधिकरणम एवात्मा भवति यथा गुणाशयो द्रव्यम इतिवत। कस्मिंश्चित् काले उत्पत्ति क्षणावच्छिन्ने द्रव्ये गुणाशयत्वं नास्ति द्रव्ये तथापि कदाचित् सत्त्वेन उत्पत्ति क्षणातिरिक्त क्षणावच्छिन्नेषु द्रव्येषु गुणाश्रयत्वमस्ति अतः तदत्यन्ताभाव गुणात्यन्ताभाव अनधिकरणत्वमेव द्रव्येषु अस्ति तदवदेव। अतः अपसिद्धान्तो नास्ति एवञ्च अव्याप्तिरपि नास्ति अत्रुच्यते। इदानीं लक्षणस्य पदकृत्यम् आचार्येण प्रतिपाद्यते। पदकृत्यम् प्रतिपदस्य सार्थकत्व प्रतिपादनाय यो वाद कथा यद्वा यह विचारः प्रवर्तते तद पदकृत्य पदेन उच्यते। अत्र अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वम् इति लक्षणं प्रदत्तं। तत्र उभयस्यापि अंशस्य विशेषण अंशस्य विशेष अंशस्य च सार्थकत्वम् उच्यते। अतः प्रति अंशस्य सार्थकत्व प्रतिपादनम लक्षणस्य प्रति अंशस्य सार्थकत्व प्रतिपादनम तत्प्रतिपादन परो यो हि विचारः तद प्रतिपद पदकृत्य पदेन स विचारः उच्यते। अत्र अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वम् ये तद्लक्षणम् तदुच्यते। अपरोक्ष व्यवहार योग्यत्वमेतदेव लक्षणमस्तु। अपरोक्ष व्यवहार योग्यत्वमेतदेव लक्षणमस्तु। अवेद्यत्व विशेषांशस्य का आवश्यकता अस्ति यतस्य आत्मा अपरोक्ष भूतः यद साक्षात् अपरोक्षात् ब्रह्म इति श्रुत्या प्रतिपाद्यते यद वा अहं प्रत्ययीभूतस्य आत्मनः सर्वदैव प्रत्यक्षता सर्वैः अभिमता तद विषये प्रत्यक्षता विषये संशयो नास्ति। अहम अर्थ विषये कस्यापि संशयो न भवति। अहम अस्मि नास्मि वा तद अहम तदबुद्ध्यः वा यद्वा अहम अर्थभूतः आत्मा प्रत्यक्षेव अस्ति यद्वा श्रुतिरेव वदति यद साक्षात् अपरोक्षात् ब्रह्म। अतः अपरोक्षत्वम् आत्मनि अस्ति। अतः अपरोक्ष व्यवहार योग्यता घटितम लक्षणम
यदि तद यदस्ति विशेषण अंशे अपरोक्ष व्यवहार योग्यत्वं तदेव लक्षणमस्तु। अपरोक्ष व्यवहार योग्यत्वं अवेद्यत्व अंशस्य का अपेक्षा किं प्रयोजनं किमर्थं विशेषणं दीयते तदुच्यते। अपरोक्ष व्यवहार योग्यता अपरोक्ष व्यवहार योग्यत्वमेव यदि लक्षणं स्यात् तदा घटादयाः जड़ पदार्थाः अपि अपरोक्ष व्यवहार योग्याः सन्ति। तदा अपरोक्ष व्यवहार योग्यत्वं यदि स्वप्रकाश लक्षणं जड़भूतेषु अपरोक्ष व्यवहार योग्येषु घटादिषु अपि एतस्य लक्षणस्य संगति स्यात्। अतः अतिव्याप्ति ये घटपटादयः पदार्थाः स्वयं स्वप्रकाशभूताः नास्ति ते लक्ष्याः एव न सन्ति परञ्च स्वयं स्वप्रकाशस्य लक्षणं यदि अपरोक्ष व्यवहार योग्यत्वम् इति क्रियेत तदा तेपि अपरोक्ष व्यवहार योग्याः अतः तत्लक्षणस्य संगमनं स्यात्। अति उच्यते अवेद्यत्वे सति इति विशेषणम्। अवेद्यत्व विशेषण दानेन तु तत्र नाति व्याप्तिः यतस्य ते अवेद्याः न सन्ति वेद्याः एव सन्ति। अतः तदेव लक्ष्यभूतं यद अवेद्यम् अथ च अपरोक्ष व्यवहार योग्यं तदेव स्वप्रकाशं तच्च स्वप्रकाश पदार्थः स एव यः वेद्यः स्यात् अथ च अपरोक्ष व्यवहार योग्यः स्यात्। घटपदादयाः अपरोक्ष योग्याः सन्ति परन्तु अवेद्याः न सन्ति। न चैवं तदेव लक्षणम् अस्तु। हम घटपटादिषु यदि अवेद्यत्व विशेषणं लक्षणे न दीयते अपरोक्ष व्यवहार योग्यत्वम् एतदेव लक्षणं क्रियते तदा घटादिषु अति व्याप्ति तदेव लक्षणमस्तु। अवेद्यत्वं स्वप्रकाशत्वम् तत् घटपदादिषु नास्ति। अन्येषु केषुचित् अपि पदार्थेषु अवेद्यत्वं नास्ति तेषां मते। अतः अवेद्यत्वं स्वप्रकाशत्वम् इत्येव लक्षणमस्तु। विशेष्यांशस्य अपरोक्ष व्यवहार योग्यता अंशस्य कापेक्षा अस्ति यतस्य लक्ष्यभूते आत्मनि अवेद्यत्व रूपस्य लक्षणस्य समन्वयः संभवति। वेद्येषु घटपटादिषु अवेद्यत्व लक्षणस्य समन्वयो नास्ति अतः व्याप्तिरूपी नास्ति अव्याप्तिरूपी नास्ति। तदुच्यते अवेद्यः आत्मा एव न भवति। अवेद्याः अन्येपि पदार्थाः सन्ति। अत्र अग्रे वक्ष्यते वेद्यत्वं नाम प्रत्यक्ष इंद्रियार्थ सन्निकर्ष जन्य वृत्ति ज्ञान विषयत्वमेव अत्र वेद्यत्वेन स्वीक्रियते। अग्रे पक्षते अतः अवेद्यपदेन अवेद्यत्वम् इति अवेद्यपदेन ज्ञान विषयत्वं न स्वीक्रियते अपितु अपरोक्ष ज्ञान विषयत्वमेव अग्रे फल व्याप्यत्वम् इत्यादि रीत्या तत्र प्रतिपाद्यते। तथा सति अवेद्यत्वमेव स्वप्रकाशम् यदि स्यात् अतीत घटादि पदार्थेषु अनागत घटादि पदार्थेषु नित्य अनिमेषु इंद्रियादिषु यद्वा परमाणुआदिषु अतीत घटस्य वेद्यत्वं नास्ति यतस्य इंद्रियादि सन्निकर्षजन्यं
जन्य ज्ञान विषयत्वमेव वेद्यत्वं प्रतिपाद्यते। तत्र अतीत घटस्य इंद्रियादि सन्निकर्षजन्य ज्ञान विषयत्वम अतीत घटस्य नास्ति। एवं अनागत घटस्य यो घटः इदानीं नोत्पन्नः भावि काले भविष्यत् काले उत्पत्स्यते स घटः इंद्रियादि सन्निकर्षजन्य ज्ञान विषयो नास्ति। अतः सोऽपि अवेद्यः एवञ्च इंद्रियाणि न प्रत्यक्ष विषयानि। प्रत्यक्ष विषयाः इंद्रियाः न भवन्ति अपितु अनुमेयाः एव भवन्ति। नित्यनिमेषु पदार्थेषु वायुरपि अनुमेयः परमाणुवादयः। अतः तत्र अनुमेय नित्य पदार्थाः ये अनुमेयाः नित्य पदार्थाः यद्वा अनुमेयाः नित्य पदार्थाश्चेति। नित्य पदार्थाः आकाशादयाः अनुमेयाः इंद्रियादयाः ते वेद्याः न सन्ति। प्रत्यक्ष ज्ञान विषयाः ते न सन्ति अतः अवेद्यत्वं यद्वा अतीतनागतयोः पदार्थयोः यद्वा अथ च नित्यम अनुमेयाः नित्यनुमेयाः नित्यम अनुमेय अनुमिति विषयाः एव न तु प्रत्यक्षादि विषयाः। एते धर्माधर्मादयाः धर्माधर्मादीनां कदापि प्रत्यक्षता न भवति अपितु धर्माधर्मादयः सुख दुख हेतुना अनुमीयन्ते। अयम धार्मिकः सुखित्वात् अयम अधार्मिकः दुखित्वात् एवं स्वकीयस्यापि अहम धार्मिकोऽस्मि सुखित्वात् अहम अधार्मिकोऽस्मि दुखित्वात् स्वकीयस्य धर्मस्य स्वकीय धर्माधर्मादीनां परकीय धर्माधर्मादीनां अनुमान विषयता एव। सुखस्य अपरा कथा सुख दुःखस्य स्वकीयं सुखम स्वकीयं च दुःखम सर्वदा प्रत्यक्षमेव भवति। परकीयं सुखम सर्वदा अनुमेयं भवति। मुख प्रसादादिना परस्य सुखस्य अनुमानं क्रियते। मुखमालिन्यादिना परस्य दुःखस्य अनुमानं क्रियते। स्वकीयं सुखम स्वकीयं दुःखम सर्वदा प्रत्यक्षमेव भवति। यद् प्रत्यक्षं नास्ति तत् सुखं दुःखमेव नास्ति। परञ्च धर्माधर्मादयः स्वकीयस्य परकीयस्य वा कदापि प्रत्यक्षीभूता न भवन्ति। यदि धर्माधर्मादीनां प्रत्यक्षता स्यात् तदा ज्योतिषां यो व्यापारः कुंडली जनपत्रिकादि दर्शनेन मदीयं भविष्य काले जायमानं यद् फलं तद् प्रतिपाद्यतां भवन्तः तद् स्वयं एव जानीमः। जानीयात् यदि धर्माधर्म से प्रत्यक्षता स्यात् कदा मदीयं धर्म फलाय उदिश्यते। मदीयो धर्मः कदा फलाय उदिश्यते तस्य फलं सुखं वा दुःखं वा भविष्यति इति स्वयमेव जानीयात्। अतः ज्योतिषां कृते यो व्यापारः स व्यापारः न प्रचलति। अतः सर्वदा एव सिद्धं यद् धर्माधर्मादीनां प्रत्यक्षता नास्ति। अतः तत्र अवेद्याः धर्माधर्मादयः
यदि वेद्यत्वम् एव स्वप्रकाशत्वं स्यात् तदा धर्मादिषु अपि अवेद्यत्व स्वप्रकाशत्व लक्षणं स्यात्। अत्र उच्यते कथं भवद्भिः धर्माधर्मादीनाम् अवेद्यत्वं स्वीक्रियते आज्ञं वेद्यत्वात्। आगमेन शास्त्रेण वेदेन ते वेद्याः। वेद्य वेद प्रतिपादित कथा व्यवहारेण जायमानं यद ज्ञानं यद्वा वेदाध्ययन वेदाध्ययनात् जायमानं यद ज्ञानं तस्य ज्ञानस्य ते विषयाः सन्ति। अतः आगम वेद्या एव सन्ति अवेद्या कथम्। अतः उच्यते फल व्याप्यता लक्षण वेद्यत्वस्य तत्र संभवः। दुविधं वेद्यत्वं फल व्याप्यत्वं वृत्ति व्याप्यत्वं च। फल व्याप्यत्वं नाम यत् यत् वेद्यता तत्र तत्र फलम् इति फल व्याप्यत्व वेद्यता। वृत्ति वेद्यत्वं नाम यत् यत्र ज्ञान विषयत्वं तत्र तत्र वृत्ति यत् वृत्ति नास्ति तद् ज्ञान विषयत्वं नास्ति यत् फलं नास्ति तद् ज्ञान विषयत्वं नास्ति इति फल व्याप्यता। तत्र द्विविधं वेद्यत्वं प्रतिपादितं। वेद्या द्विविधा भवन्ति। अतः ज्ञानं द्विविधं फल व्याप्यं ज्ञानं वृत्ति व्याप्यं ज्ञानं। फल व्याप्यं ज्ञानं तदेव भवति यद् ज्ञानं तत्र फलं यत् फलं नास्ति तद् ज्ञानं नास्ति। एवं वृत्ति व्याप्यं ज्ञानं यत्र वृत्तिः तद् यत्र ज्ञानं तद् वृत्तिः यत्र वृत्तिर्नास्ति तद् ज्ञानं नास्ति तद् विषयत्वम्। अतः फल व्याप्यं वृत्ति व्याप्यं द्विविधं ज्ञानं तस्य ज्ञानस्य वृत्ति व्याप्य फल व्याप्ति ज्ञानस्य विषय भिन्न भिन्न विषयाः फल व्याप्य वृत्ति व्याप्य ता लक्षण वेद्यत्व। अत्र ग्रंथकारेण फल व्याप्यता लक्षण घटत्वं उक्तम् परन्तु फलं किम् अत्र ग्रंथे न विद्यते। अतएव तत्रैव नयन प्रसादनी टीका द्रष्टव्या। तत्रुच्यते यदि येषां पार्श्वे नयन प्रसादिनी टीका नास्ति तद स्वयमेव लेखनीयम्। फलावच्छिन्नं चैतन्यम् फलावच्छिन्नं चैतन्यम् अभिव्यक्तं फलं भवति। विषयावच्छिन्नं चैतन्यम् अभिव्यक्तं फलं भवति। विषयावच्छिन्नं चैतन्यं घटाद्यवच्छिन्नं चैतन्यम् अभिव्यक्तं फलम् अभिव्यक्तं फलम्। तो यत्र यत्र विषयावच्छिन्न चैतन्यम् अभिव्यक्तं यत्र यत्र ज्ञानं तत्र तत्र विषयावच्छिन्नं चैतन्यम् अभिव्यक्तमिति ज्ञानस्य फलवेद्यता तदेव फलपदेन उच्यते। विषयाभिव्यक्तं विषयावच्छिन्नं चैतन्यं फलपदेन उच्यते। तद्व्याप्यं ज्ञानं फलव्याप्य ज्ञानमिति उच्यते। तस्य ज्ञानस्य विषयः
फल व्याप्य वेद्यता, फल ज्ञान वेद्यम, फल व्याप्यता फल वेद्यम अतः अभिव्यक्तम चैतन्यमिति कथनेन, अभिव्यक्ति अपेक्षित है का अभिव्यक्ति यया अभिव्यक्त्या चैतन्यम अभिव्यज्यते सा अभिव्यक्ति का तत्त्रैवतिकायाम उत्तम अभिव्यक्तिश्च इंद्रिय द्वारा अर्थ सन्निकृष्ट मनः परिणाम विशेषः अभिव्यक्ति, इंद्रिय द्वारा अर्थ सन्निकर्ष मनः परिणाम विशेषः अभिव्यक्ति, मनः परिणाम विशेषः वृत्ति उच्यते, परंच सा मनः परिणामः यदि इंद्रिय द्वारा अर्थ सन्निकृष्टम अंतःकरण परिणामः, इंद्रिय द्वारा अर्थ सन्निकृष्टस्य अंतःकरणस्य यः परिणामः स एव अभिव्यक्ति उच्यते। तया अभिव्यक्त्या अभिव्यक्तम चैतन्यम फलम उच्यते। अतः तद फलम उच्यते तद फल व्याप्य ज्ञान विषयत्वमेव फल व्याप्यत्वं स्वीक्रियते। तत्र तेषु नित्र अतीन्द्रियेषु पदार्थेषु नास्ति कथमिति धर्मादीनां ज्ञानं तु जायते, परंतु धर्मादयः इंद्रिय सन्निकृष्टा न सन्ति, केनापि इंद्रियेण सह धर्मादीनां संसर्गः सन्निकर्षः नास्ति। अतः अर्थ सन्निकृष्ट मनः परिणाम रूप विशेषः वृत्ति न तत्र भवति। अतः एवं ये अतीत अनागत घटपटादयः पदार्थाः ते इंद्रिय सन्निकृष्टाः न भवन्ति। अतः अर्थ सन्निकृष्ट मनः परिणाम विशेष रूप अभिव्यक्ति न जायते। अतः अभिव्यक्तम विषयावच्छिन्नम घटाद्यवच्छिन्नम चैतन्यम अभिव्यक्तम न भवति। अतः फलता तत्र नास्ति। अतः फलता भावात् तत्र फल व्याप्यत्वं नास्ति। अतः वेद्यत्वं तत्र न संभवति, अवेद्यत्वं तत्र संभवति। अतः यदि अवेद्यत्वमेव लक्ष्यं यदि स्यात् तदा तेषु ये अवेद्याः सन्ति अतीत अनागत घटादि पदार्थाः नित्यन्मेया धर्मादयाः तत्र अर्थ सन्निकृष्ट मनः परिणाम विशेष रूपा अंतःकरण से वृत्तिर न भवति या अभिव्यक्ति पदेन उच्यते। अतः अभिव्यक्त्या अभिव्यक्तं चैतन्यं न जायते। अतः तत्र फल व्याप्त वेद्यत्वं नास्ति। इति या वेद्यत्वमेव स्वप्रकाशत्वम् उच्येत तदा तत्र अतिव्याप्ति अवश्यमेव दुरद्धरः भविष्यति। अतः अपरोक्षत्व अवेद्यत्वे सति परोक्ष व्यवहार योग्यत्वम् इत्यपि प्रदत्तम्। तत् अपरोक्ष व्यवहार योग्यत्वम् अपि प्रदत्तम्। अतः विशेषणांशस्य अवेद्यत्वांशस्य तत्र अतीतनागत पदार्थेषु नित्यनिमेय पदार्थेषु अवेद्यत्वांशस्य संभवेते।
अपरोक्ष व्यवहार योग्यत्वं नास्ति घटपटादिषु पदार्थेषु अवेद्यत्वं नास्ति अपितु वेद्यत्वमेव अस्ति। अपरोक्ष व्यवहार योग्यता तु अस्ति परंतु विशेषण अंशः नास्ति। अतः विशेषणस्य सार्थक्यता घटपटादिषु अपरोक्ष पदार्थेषु लक्षण व्यावृत्त अपरोक्ष व्यवहार योग्यता तो अवेद्येषु नित्यनिमेषु पदार्थेषु अतिव्याप्ति निराकरणाय अत अपरोक्ष व्यवहार योग्यता इति लक्षणम्। अवगतम न अति तत्र विशिष्ट शब्द तत्र उच्यते धर्माधर्मादीनां कथम वेद्यता नास्ति वेद्यता कथम स्वीक्रियते तत्फल व्याप्यत्व वेद्यस्व तत्प्रभाव तदेव उच्यते विशिष्ट शब्द प्रमाण बलात् तदाकारधी वृत्ति समुल्लास मात्रादेव तद व्यवहारः केस तद व्यवहारः धर्मादीनां व्यवहारः। विशिष्ट शब्द प्रमाण विशिष्ट शब्दः धर्मबोधकः वेद शब्दः तद विशिष्ट शब्दस्य प्रामाण्यं प्रमाण विशिष्ट शब्दः प्रमाणं कथं प्रमाणं विशिष्ट शब्दः प्रमाणं वेद पठितत्वात् वेद वाक्यत्वात् वेद वाक्य भूतः विशिष्ट शब्दः प्रमाणं तस्य प्रमाणस्य प्रबलात्वात् तत् प्रमाणस्य प्रामाण्यं तदेव संभवते यदि कश्चित् विषयः तत्र ज्ञान विषयत्वेन प्रतिपाद्यः स्यात् तद प्रमाण बलात् तदाकार वृत्ति धर्माकार वृत्ति समुल्लासः विशिष्ट शब्दः कश्चित् तद विशिष्ट शब्द प्रमाण बलात् तदाकारः धर्माकारः धी अंतःकरण वृत्ति धी वृत्ति अंतःकरण वृत्ति समुल्लासः समुल्लसति वृत्ति तद समुल्लास मात्रेण तद व्यवहारः धर्मादीनां व्यवहारः न अन्यः काचित् तेषां प्रत्यक्षतायाः तेषां ज्ञानाय वा रीतिः अस्माभिरभिमता इति वेदवादीनां प्रक्रिया। कथं भो धर्मादीनां प्रत्यक्षता एव नास्ति नहीं प्रत्यक्षता नास्ति योगी प्रत्यक्ष गम्यता तु तत्र भविष्यति यतस्य योगिनां वैशिष्ट्यमिदं यत् सर्वसामान्य पुरुष अवेद्यस्यापि विषयस्य वेद्यता तेषां कृते योगिनां कृते भवति अस्माभिरवेद्यानपि विषयान् योगिनाः जानन्ति अतः प्रत्यक्षीकुर्वन्ति। अतः योगिनाम् अस्मत् पक्षतः अन्य प्रत्यक्ष योग्यता अस्ति सर्वसामान्य पुरुषेभ्यः काचित् विलक्षणा प्रत्यक्ष योग्यता प्रत्यक्ष करण सामर्थ्यम प्रत्यक्ष करण शक्ति योगिनाम अस्ति अतएव सर्ववेद्यता तेषां कृते उच्यते। यदि धर्मादीनां प्रत्यक्षता
माँ भवतु धर्मादीनां प्रत्यक्षता अस्माकं, परंतु योगिनां प्रत्यक्षता तत्र संभवति। योगिनाः धर्मादीनपि प्रत्यक्षीकुर्वन्ति। यदि न वयं प्रत्यक्षीकुर्मः धर्मादीन मा कुर्मो नाम, परन्तु योगिना तो करिष्यन्ति तान् योगी प्रत्यक्ष गम्यता अपरोक्षत्वं धर्मादीनां। योगी प्रत्यक्ष गम्यता अस्ति धर्मादीनाम्, अतः परोक्षत्वम् इति नाच। अपरोक्षत्वं प्रत्यक्षत्वं धर्मादीनां योगी प्रत्यक्ष गम्यतयापि न संभवति। कथं न संभवति? चोदनैक प्रमाण वेदत्वात् तेषां धर्मादीनां चोदनानां प्रवर्तना। वेद प्रवर्तना वाक्यं तद वेद प्रवर्तना वाक्य प्रामाण्य वाक्य प्रमाण वेद्यता एव अस्ति। तत्र आहारः संध्यामुपासीत ज्योतिष्ठो निजेश्वर कामः इत्यादि धर्मानां न ब्राह्मणो हन्यात् न वासुरां पिबेत इत्यादि ये चोदना वेद प्रवर्तना तत् वेद प्रवर्तना एकं प्रमाणम। तत्र धर्मादीनाम् एकं प्रमाणम वेद प्रवर्तनम तद वेद्यत्वम्। अतः प्रत्यक्ष वेद्यता कथंचिदपि नास्ति। किन्तु योगी प्रत्यक्ष वेद्यतापि नास्ति। मा भवेत सर्व मानव प्रत्यक्ष वेद्यता न स्यात्, प्रत्यक्ष गम्यता न स्यात् धर्मादीनां। योगी प्रत्यक्ष गम्यता कथं निराक्रियते? योगी प्रत्यक्ष गम्यता तो स्वीकरणीया भवद्भिः इति न स्वीक्रियते। यदि न स्वीक्रियते तो यान विषयान् वयं प्रत्यक्षीकुर्मः साक्षात् कुर्मः तानेव विषयान् यदि योगिनः प्रत्यक्षीकुर्वन्ति साक्षात् कुर्वन्ति, ये अस्माभिः अवेद्याः विषयाः तान् अस्माभिः अवेद्यान् अप्रत्यक्षीभूतान् असाक्षात्कृतान् विषयान् यदि योगिनः न प्रत्यक्षीकुर्वन्ति तदा अस्माकं योगिनां मध्ये किं वैशिष्ट्यं स्यात्? न च एतावता सर्वदर्शित्वाभावः योगिनां। वयं सर्वदर्शिनः न सन्ति, समासु सर्वदर्शित्वाभावः। अतः ये प्रत्यक्ष योग्याः न सन्ति धर्मादयः तान् वयं न साक्षात् कुर्मः न प्रत्यक्षीकुर्मः। यदि च योगिनः अपि न साक्षात् कुर्वन्ति तान् अस्माभिरवेद्यान् विषयान् तदा योगिनः अपि सर्वदर्शिनः न भविष्यन्ति। अतः सर्वदर्शित्वाभावः योगिनाम् एतेन इति न एतद् कथित्वम् एतद् न कथयितुं शक्यते। धर्मादीनां प्रत्यक्षता प्रत्यक्ष योग्यता प्रत्यक्ष गम्यता योगिनां नास्ति। अतः योगिनाः सर्वदर्शिनः न सन्ति इत्यपि न वदितुं शक्यते। कथं? सर्वदर्शित्व शब्देन योग सर्वदृष्टित्वस्य व्यवस्था। सर्वदर्शित्वं नाम योग्य सर्वदृष्टित्वम्। सर्वदर्शी योग सर्वद्रष्टा। सर्वदर्शित्वं
योग सर्वदृष्टित्व तदेव, अर्थात एन इंद्रियेण यो विषयः प्रत्यक्ष योग्यः तम विषयम् इंद्रिय सन्निकृष्टमपि, तम विषयम् इंद्रिय असन्निकृष्टमपि यतस्य तत् प्रत्यक्ष योग्यम तद प्रतीक्षी कुर्वन्ति योगिनः एतदेव सर्वदृष्टित्वम्। वयं तु यह विषयः इंद्रिय सन्निकृष्टः नास्ति, इंद्रिय असन्निकृष्टान् विषयान् वयं न जानीमः न प्रत्यक्षी कुर्मः, अतः वयं न सर्वदर्शिनः। योगिश्च यो विषयः इंद्रिय सन्निकृष्टः नास्ति तं विषयमपि योगी प्रत्यक्षी करोति साक्षात् करोति, अतः योगी सर्वदर्शी। अतः उच्यते सर्वदृष्टित्वं योग्य सर्वदृष्टित्वं। यो योग्याः प्रत्यक्ष योग्याः सर्व पदार्थाः, योग्य प्रत्यक्ष योग्याः सर्व पदार्थानां या दृष्टा प्रत्यक्ष दृष्टा सा एव प्रत्यक्ष, सा एव सर्वदृष्टा सर्वदर्शी इति उच्यते। यत् अतिशयो दृष्टः अतिशयः स एव, यत्र अतिशयो दृष्टः सा स्वार्था न तिलंघना। असमत्तः यो अतिशयः योगिषु दृष्टः सा अतिशयः स्वार्थं नातिलंघयति इति स्वार्था अनतिलंघनातेव। तत्र स्वार्थं नातिलंघयति, अतः प्रत्यक्ष योग्याः एव विषयाः, प्रत्यक्ष इंद्रिय प्रत्यक्ष योग्याः एव विषयाः प्रत्यक्ष विषयाः भवन्ति, इंद्रिय सन्निकर्ष योग्याः एव विषयाः प्रत्यक्ष योग्याः भवन्ति इति स्वार्थम्। ततः तस्या अतिलंघनं योगी ज्ञानेऽपि नास्ति। कः अतिशयः तत्र दूर सूक्ष्मात् दृष्टौ, दूरदेशस्थः यो हि विषयः स अस्माकम् इन्द्रियैः असन्निकृष्टः, अतः अस्माभिः स विषयः प्रत्यक्षी न क्रियते। योगिभिश्च योगिनश्च दूरस्थस्यापि विषयस्य प्रत्यक्षी कुर्वन्ति। अयम् अतिशयः। अन्यश्च अतिशयः कः? सूक्ष्मात् दृष्टि। द्रोणुक त्रसोणोः तु परिज्ञानं भवति, परन्तु द्रोणुके उद्भूत रूपत्वं समागतं नास्ति, अतः अस्माभिः प्रत्यक्षी न क्रियते। परन्तु सूक्ष्मस्य द्रोणुकस्य परिज्ञानं योगिभिः क्रियते। योगिनां कृते उद्भूत रूपत्वं महत्त्वं च कारणं न भवति। एवं द्वितीयः अतिशयः। न रूपे श्रोत्र वक्तृता। रूपं चक्षुषः एव योगिनः पश्यन्ति। गंधम घ्राणेन जिघ्रन्ते। रसम रसनेन्द्रियेण आस्वादयन्ति। अतः रूपे श्रोत्र वक्तृता नास्ति। रूपं न श्रोत्रेण गृह्णन्ति। अतः यो विषयः येन इंद्रियेण प्रत्यक्ष योग्यः तमेव विषयं योगिनः प्रत्यक्षी कुर्वन्ति। तत्र
अतिशयः एतदेव अतिशयः यत्र स्वार्थस्य लङ्घनं नास्ति यस्य विषयस्य येनेन्द्रियेण ग्रहणं भवति तेनैव इन्द्रियग्राहता तस्य विषयस्य दूरसूक्ष्माति दृष्टौ तत्र अतिशयः अस्ति इति न्यायात् अतो धर्माद् व्यवच्छेदार्थम अपरोक्ष व्यवहार योग्यत्वे सति विशेषणम् अतः धर्मादिषु अतिव्याप्ति न स्यात् अतः अपरोक्ष व्यवहार योग्यत्वं विशेषणं प्रदत्तम् भवतु नाम अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वम् लक्षणम् अवेद्यत्वम परिभाषितम अवेद्यत्वम परिभाषितम फल फल व्याप्यता लक्षण वेद्यत्व अभाव वेद्यत्वम अव्यक्तम चलम चैतन्यम फलम तद फल फल व्याप्य ज्ञान विषयत्वम तत्र वेद्यत्वम प्रतिपादितम सारल्येन वक्तव्यम यद इंद्रिय सन्निकर्ष जन्य ज्ञान विषयो नास्ति स अवेद्य अवेद्य अपरोक्ष व्यवहार योग्यता तो तद्वदेव अस्ति एतत् लक्षणम् अज्ञानम् अंतःकरणम् तद्धर्मेषु इच्छादिषु सुक्तिरतादिषु लक्षण प्रतिव्याप्ति अज्ञानम अहम अज्ञोस्मीति अज्ञानाकार वृत्तिर्भवति अतः अज्ञानस्य अपरोक्ष व्यवहार योग्यता अस्ति अवेद्यता कथम अस्ति तत्र अज्ञान से इंद्रिय सन्निकर्ष जान अज्ञानम इंद्रिय सन्निकर्ष जन्य ज्ञान विषयो नास्ति अतः अवेद्यतापि अज्ञाने अस्ति अज्ञानम अविद्या पदेन उच्यते अस्माकं लये यद प्रसिद्धम अज्ञानम न ज्ञानाभाव रूपः अपि तु अज्ञानम अविद्या अहम अज्ञः इति अज्ञानाकार वृत्तिर्भवति अतः परोक्ष व्यवहार योग्यता अज्ञाने अविद्यायाम् अस्ति एवंच इंद्रिय सन्निकर्ष जन्य ज्ञान विषयतापि नास्ति अतः वेद्यत्वमपि अस्ति अग्रे अंतःकरणम् एतस्य पूर्वं वेदांत परिभाषायामेव प्रतिपादितम् अंतःकरणस्य अंतःकरण विषया काचित् वृत्तिर्न भवति अपितु अंतःकरणस्य इंद्रियजन्य ज्ञान विषयता नास्ति अस्माकं मते नैयायिक मते अस्ति यतस्य तेषां मते अंतःकरणं मनः तदिन्द्रिय रूपम अतः इंद्रियस्य प्रत्यक्ष विषयता नास्ति अतः तेषां मतेपि प्रत्यक्ष विषयता नास्ति अवस्माकं मतेपि इंद्रिय सन्निकर्ष जन्य ज्ञान विषयता नास्ति अतः अवेद्यतापि अंतःकरणस्य अहम अहमिति प्रतीतिर्भवति प्रतीत्या अपरोक्ष व्यवहार योग्यता च अस्ति अंतःकरणस्य धर्माः प्रत्यक्ष योग्याः धर्माः सुख दुःखादयः इच्छादयः अंतःकरण धर्म इच्छादिषु अंतःकरण धर्म सुख दुःखादि इच्छादिः तत्र अहम इच्छामि अहम सुखी अस्मि अहम दुखी अस्मि इति सुख दुख इच्छादीनां अपरोक्ष व्यवहार योग्यता अस्ति परंच तद
तेषाम् इंद्रिय सन्निकर्ष जन्य ज्ञान विषयता नास्ति यतः वेद्यता एव अस्ति सुक्तिरेताति शुचः ये प्रातिभाषिकाः पदार्थाः सन्ति सुक्तिरेतं रज्जुः सर्पः तेषामपि इंद्रिय सन्निकर्षः नास्ति तद विषयकमपि ज्ञानम् इंद्रिय सन्निकर्षजन्यं नास्ति अतः अवेद्यत्वं तत्रापि अस्ति एवञ्च सुक्तिरजतं पश्यामि रज्जुसर्पं पश्यामि इति अपरोक्ष व्यवहार योग्यता अस्ति अतः अवेद्यत्वमपि अस्ति तेषु अविद्या अंतःकरण धर्म सुख दुखादि इत्यादिषु सुक्तिरेतादिषु अवेद्यत्वमपि तादृशं यथा यादृशम् अवेद्यत्वं भवति परिकल्पितं तादृशम् अवेद्यत्वं तत्र अस्ति अपरोक्ष व्यवहार योग्यता च अस्ति अतः लक्ष्यस्य अपि विवक्षति तदवस्था इति पूर्वपक्षः तेषां फलव्याप्यत्वाभावेन उत्तरम् एकेनैव वाक्येन उत्तरमस्ति तेषां फलव्याप्यत्वाभावेन अवेद्यत्वात् तेषां फलव्याप्यत्वाभावेन वेद्यत्वात् पूर्वपक्षत्वेन तदेव स्पष्टयति तेषाम् अज्ञानंताकरण तद्धर्मादीनां फलव्याप्यत्वाभावेन वेद्यत्वात् अहम् अज्ञः इत्यादि परोक्ष व्यवहार योग्यत्वादिति उच्यते सत्यं तत्र फलव्याप्यत्वाभावेन अवेद्यतापि अस्ति अहम् अज्ञः इति परोक्ष व्यवहार योग्यतापि अस्ति परञ्च अवेद्यता तो तत्र अस्ति परंतु अपरोक्ष व्यवहार योग्यता नास्ति कथं भो अवेद्यता नास्ति तत्र अध्यस्ततया एव तेषां सिद्धेः ते अज्ञानम् अंतःकरण धर्माः सुक्तिरतादयः प्रातिभाषिकाः समेपि आत्मन्यध्यस्ताः अतः यस्मिन् आत्मनि अधिष्ठान भूते आत्मनि अध्यस्ताः ये तस्य आत्मनः एव अपरोक्षतास्ति अपरोक्ष व्यवहार योग्यतास्ति तस्य अधिष्ठानस्य अपरोक्ष व्यवहार योग्यतया अध्यस्तानामपि अपरोक्ष व्यवहार योग्यता परिचीयते साक्षात अपरोक्ष व्यवहार योग्यता अधिष्ठान भूतात्मातिरिक्ता साक्षात अपरोक्ष व्यवहार योग्यता अत्र नास्ति अतः अवेद्यत्वं तु अत्र अस्ति परन्तु एतेषां पूर्व कथितानां अपरोक्ष व्यवहार योग्यता नास्ति अध्यस्ततया तेषां सिद्धे ननु अपरोक्षमिति व्यवहार दर्शनात् तद्योग्यता तत्र कल्पनीया इति चेत् उत्तर भवन्तः प्रतिपादयन्ति तेषाम् अध्यस्तत्वात् सिद्धेः अध्यस्ततया तेषां सिद्धेः अतः अपरोक्ष व्यवहार योग्यता नास्ति कथं न भो अपरोक्षम् इति व्यवहारः दृश्यते अपरोक्षम् अज्ञानम् अपरोक्षम् अन्तःकरणम् अपरोक्षं सुखम् अपरोक्षं दुःखम् अपरोक्षं सुक्तिरहितम् अपरोक्षः रज्जु सर्पः अपरोक्ष व्यवहार दर्शनम यदि जायते तत्र अपरोक्ष व्यवहार योग्यता कल्पनीया अतः अपरोक्ष व्यवहार दर्शनात् अपरोक्ष व्यवहार योग्यता यत्
यत्र यत परोक्ष व्यवहार दर्शनम तद अपरोक्ष व्यवहार योग्यता। और यत्र अपरोक्ष व्यवहार योग्यता नास्ति तद अपरोक्ष व्यवहार दर्शन नास्ति। इयं व्याप्ति। यत्र व्यवहार योग्यता, यद व्यवहार योग्यता तत्र अपरोक्ष दर्शन। व्यवहार दर्शनात् अपरोक्ष यत्र अपरोक्ष व्यवहार दर्शनम तत्र अपरोक्ष व्यवहार योग्यता। इयं व्याप्ति न संभवति रजतादि व्यवहार अयोग्येति। अतः यत्र अपरोक्ष व्यवहार योग्यता तत्रैव संभविष्यति व्यवहार दर्शन। यत्र व्यवहारः तत्र योग्यता इति। यतस्य व्यवहार दर्शनम यत्र अपरोक्ष व्यवहार दर्शनम तद अपरोक्ष व्यवहार योग्यता। एतदेव व्याप्ति। एतेन व्याप्ति संभवति। यत्र व्यवहार यत्र व्यवहार दर्शनम तत्र योग्यता। यत्र योग्यता नास्ति तद व्यवहार दर्शनम नास्ति। यतस्य व्यवहार दर्शनम व्याप्यम योग्यता च व्याप्ता। अपरोक्षमिति व्यवहार दर्शनात् योग्यता कल्पनीया। अर्थात यत्र यत्र अपरोक्ष व्यवहार दर्शनम तत्र तत्र अपरोक्ष व्यवहार। व्यवहारम व्यवहारः व्याप्यः योग्यता च व्यापिका। अतः व्यवहारः योग्यतां विहाय अन्यत्र न तिष्ठति। इयं व्याप्ति। रजतादि व्यवहार योग्य व्यवहारा अयोग्येति। रजतादि व्यवहार योग्य व्यवहार योग्यता नास्ति। अतः रजतादि व्यवहार योग्यता तत्रैव भाव्यम। यतस्य व्यवहार दर्शनेन व्यवहार योग्यता प्रतिपाद्यते। अर्थात यत्र व्यवहार दर्शनम तत्र व्यवहार योग्यता भाव्यम। अयत्र व्यवहार योग्यता नास्ति तत्र व्यवहार दर्शनेन नाभ्याव्यम। तत्र इयं व्याप्ति व्यभिचरिता रजतादि व्यवहार अयोग्ये सुक्ति सकलौ सुक्ति खंडे रजतादो यो व्यवहारः आभूषणादि निर्माणादिकं निर्मिति इत्यादि व्यवहारः सज व्यवहारः सुक्ति खंडे नास्ति। अतः तत्र व्यवहार योग्यता नास्ति। परंतु रसादि व्यवहार दर्शनम भवति। इदं रजतम इति रजतादि व्यवहार दर्शनम तो भवति। परंच यद रजतादि व्यवहार दर्शनम स्यात् तत्र व्यवहार योग्यता रजतादि व्यवहार योग्यता स्यात्। परंतु सुक्ति सकले इयं व्याप्ति व्यभिचरिता। सुक्ति खंडे रजतादि व्यवहार दर्शनम भवति। इदं रजतम इति रजतादि व्यवहार दर्शनम तो भवति। परंतु सुक्ति खंडे रजतेन यह व्यवहार संपाद्यते स व्यवहारः सुक्ति खंडेन न संपादयितुं शक्यते। अतः रजतादि व्यवहार अयोग्यता वर्तते। व्याप्तिस्तु भवद्भिः प्रतिपादितं यत्र व्यवहार दर्शनम
एतादि व्यवहार दर्शनम तत्र व्यवहार योग्यता। व्यवहार दर्शनम तु जातम व्यवहार योग्यता नास्ति। अतः अपरोक्ष व्यवहार दर्शन मात्रेण तेषां पूर्वोक्त अविद्या अंतःकरण धर्मादीनां अपरोक्ष व्यवहार योग्यता कल्पयितुं न तदेव उच्यते। भवतु नाम ये अध्यस्ता पदार्थाः पूर्व पक्षे अद्वैतिनां सिद्धान्ते एव आक्षेपः क्रियते। यदि अध्यस्तानाम् अपरोक्ष व्यवहार योग्यता नास्ति, अवेद्यत्वं वस्तूनाम् अपरोक्ष व्यवहार योग्यता नास्ति, तदा भवतान्नयतु आत्मातिरिक्ताः समेऽपि पदार्थाः अध्यस्ता एव सन्ति। अतः अध्यस्तानां यदि अपरोक्ष व्यवहार योग्यता नास्ति, ननु अवेद्यत्व से विशेषण से अवेद्यत्व विशेषणं घटपटादीनां पदार्थानां व्यवच्छेदाय कृतम्। तद व्यवच्छेदार्थं कृतं तेषां व्यवच्छेदः भूत् यतस्य तत्र अपरोक्ष व्यवहार योग्यता अस्ति। एतेन तु संजातं यद अध्यस्तानां पदार्थानां आरोपितानां पदार्थानां अपरोक्ष व्यवहार योग्यता अस्ति एवं नहीं। अतः घटपटादयः अपि पदार्थाः अध्यस्ता एव सन्ति। अतः तेषामपि अपरोक्ष व्यवहार योग्यता न भविष्यति। तेषां व्याव्यक्त्यर्थं यद् अवेद्यत्व पदस्य दानं विशेषण कोटौ प्रविष्टं तत्र अवेद्यत्व पदस्य आवश्यकता न संभविष्यति। अपरोक्ष व्यवहार योग्यत्वं स्वप्रकाशत्वम् इत्येव स्यात्। नन्येवं सति अवेद्यत्व विशेषण से न व्यवच्छेद्यम् अस्ति। व्यवच्छेदाः ते भवन्ति ये परोक्ष व्यवहार योग्या घटपटादयाः तत्र लक्ष्यस्यति व्याप्ति न भवेत् तद व्यवच्छेदार्थम अवेद्यत्व विशेषणम्। यदि अध्यस्त पदार्थानां परोक्ष व्यवहार योग्यता नास्ति, अतः अपरोक्ष व्यवहार योग्यत्वेनैव तेषां व्यवच्छेदो भविष्यति। त्वन्मते घटादेरपि अध्यस्तया परोक्ष व्यवहार योग्यत्वाभावात्। मय्यं व्यवहार दशायां तेषां प्रत्यक्ष प्रमाण विषयाणाम् अपरोक्ष व्यवहार योग्यता अंगीकारात्। अध्यस्तानां पदार्थानां अज्ञानादि पदार्थानां व्यवहार दशायामपि प्रमाण विषयता अस्माभिः नास्ति। अत्र अवधेयं सर्वैः प्रत्यक्षता अज्ञानस्य अंतःकरणस्य धर्माधर्मादीनां प्रातिभाषिकानां स्वीक्रियते, परंतु प्रमाण विषयत्वं न स्वीक्रियते। कथमिति तत्र ते साक्षी वेद्याः साक्षी ज्ञानम प्रमाणत्वेन नाभिमतम् साक्षी ज्ञानम। अतः साक्षी वेद्याः सावधानेन श्रोतव्यं भवति। अतः साक्षी वेद्याः पदार्थाः प्रमाण विषयाः न भवन्ति। यतस्य साक्ष्य ज्ञानम
प्रमाण ज्ञानम नास्ति। कथमिति साक्षी ज्ञानम प्रमाण ज्ञानम नास्ति यतस्य साक्षी ज्ञानम साक्षी रूपम ज्ञानम साक्षिणा भासते पदार्थाः साक्षी ज्ञानम बाध विषयकम अपि भवति बाधित विषयकम भवति सुक्तिरेतादि विषयकम अपि अस्ति साक्षी ज्ञानम अतः बाधित विषयकम अस्ति एवंच अंतःकरणादि विषयकम अस्ति अतः बाधित विषयकम अस्ति साक्षी ज्ञानम बाधित विषयकम अबाधित विषयकम अतः साक्षी ज्ञानम प्रमाणत्वेन सिद्धांते नाभिमतम अतः तत्प्रमाण नास्ति घटपटादि विषय ज्ञानानां प्रमाणम ज्ञानानि प्रमाणत्वेन प्रमात्वेन असमाधि अभिमतानि तत्र व्यवहार दशायां तेषां घटपटादीनां अपरोक्ष योग्यानां प्रत्यक्ष प्रमाण विषयाणाम अपरोक्ष व्यवहार योग्यता अंगीक्रियते अतः वेद्यत्वदानेन तेषां निवृत्तिः क्रियते अतः अवेद्यत्वं तेषां निवृत्त्यर्थं दीयते। अत्र पदकृत्य अधिकृत्य अत्र लक्षणान्तरम् ऊहनीयमस्ति लक्षणमस्ति अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वम् अत्र उच्यते अवेद्यत्वे सति अपरोक्षत्वम् इत्येव लक्षणमस्ति अपरोक्षत्वम् घटपटादिषु अपि अस्ति परन्तु अवेद्यत्वं नास्ति एवंच अपरोक्षत्वम् अध्यस्तेषु पदार्थेषु नास्ति अवेद्यत्वम् अस्ति आत्मनि अवेद्यत्वमपि अस्ति अपरोक्ष व्यवहार अवेद्यत्वमपि अपरोक्षत्वमपि अस्ति तदेव लक्षणं स्यात् इति व्यभिचाराभावात् अस्य लक्षणस्य क्वचिदपि व्यभिचारः नास्ति एतद् लक्षणस्य ये दोषाः व्याप्ति अव्याप्ति दोषाः ते न सम्भवन्ते अतः इदं लक्षणं व्यभिचरितं नास्ति सत्यं यदि अवेद्यत्वे सति अपरोक्षम् इत्येव लक्षणं भविष्यति तदा घटादीनाम् अपरोक्षता अपरोक्ष ज्ञान विषयत्वेन स्वीक्रियते तद्वदेव अपरोक्षत्वमात्मना स्वीक्रियेत तदा अपरोक्ष ज्ञान विषयत्वेन परोक्षत्वम् आत्मना स्वीक्रियेत अत्रापि तथा व्याघातः एकत्र अपरोक्ष ज्ञान विषयत्वाभावः उच्यते अवेद्यत्वपदेन अपरोक्षत्वपदेन च अपरोक्ष ज्ञान विषय अपरोक्ष पदेन अपरोक्ष ज्ञान विषयत्वम् उच्यते इति व्याघातः मा भवेत् अतएव उच्यते अपरोक्ष व्यवहार योग्यत्वम् तत्र योग्यतायाः लक्षणं प्रदत्तमेव योग्यत्वात्यन्ताभावनधिकरणत्वमिति विभ्रमो मा भूत् इति व्यवहारेण प्रतिवादिनां विसम्प्रतिपन्नेन तदेव स्पष्टीक्रियते न कश्चित् दोषः अतः एतादृशः व्याघात विभ्रमः मा भूत् तद व्यवहारेण प्रतिवादीनां प्रतिपन्नत्वेन यतस्य अपरोक्षत्वं प्रतिवादीनाम् अपि अपरोक्ष ज्ञान विषयत्वेन सुसंपन्नम् अतएव स्पष्टीक्रियते न कस्य दोषः यदि च
अपर अवेद्यत्वे सति अपरोक्षत्वं स्वीक्रियेत तदैव दोषः। यदि अपरोक्ष व्यवहार योग्यत्वं प्रतिपाद्यते तदा न दोषः। अत्र उच्यते कथं तर्हि अवेद्यस्य व्यवहार योग्यत्वं। भवद्भिः उच्यते अवेद्यत्वे सति अपरोक्ष व्यवहार योग्यत्वम्। अवेद्यस्य व्यवहार योग्यता एव न संभवति। यतस्य वेद्याः ज्ञान विषयीभूताः पदार्थाः एव व्यवहार योग्याः भवन्ति। ज्ञात विषयको व्यवहारः संभवति। अत्र अवेद्यत्वमपि प्रतिपाद्यते व्यवहार योग्यत्वमपि प्रतिपाद्यते। तत्र पूर्वादिना शंका क्रियते अवेद्य से भो व्यवहार योग्यता कथम। तस्य या आशंका ताम आशंकाम निराकरोति। किं भो अवेद्य से व्यवहार योग्यता न किम अवेद्य व्यवहार हेलो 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 कौन शोर मचा रहा है। हेलो हाँ हेलो ठीक है अभी। तत्र यो हि प्रश्नः तत्र आक्षेप्यते प्रश्ने आक्षेपः क्रियते किं भवद्भिः अवेद्यत्वे व्यवहार विषयत्वं न स्यात् इति अनिष्टं प्रसंजनम्। यदि व्यवहार अवेद्यत्वे व्यवहार विषयत्वम् इति अनिष्ट प्रसंजनम्। अवेद्यः यदि व्यवहार विषयः स्यात् तदा अनिष्ट प्रसक्ति स्यात्। अवेद्य पदार्थाः कुत्रापि व्यवहार विषया न भवन्ति। एतदेव किम् अवेद्यस्य व्यवहार योग्यता न भवति इति सम्पाद्यते। उत व्यवहार विषयत्वात् अवेद्यत्वानुमानं वेद्यत्वानुमानं क्रियते। आत्मा स्वयं स्वप्रकाश पदार्थः वेद्यः अपरोक्ष व्यवहार विषयत्वात् इति अनुमानं क्रियते। तत्र उच्यते उभयत्रापि शंका भवतां न उदेति। तत्र प्रथम आशंका यदि अवेद्यं स्यात् तदा व्यवहार विषयो न स्यात् इति अनिष्ट प्रसंजनम्। आपातपादको उभयो परेषां सिद्धेः भवतां मते आपाद्यम अवेद्यम व्यवहार विषयम् आपादकम् उभयम् अप्रसिद्धेः आपाद्यपाद यतस्य भवतां मते कश्चित् अवेद्यः भवत्येव नहि। अवेद्यो व्यवहार विषयो न भवति यतस्य समेपि व्यवहार विषया भवतां मते समेपि वेद्या भवतां मते अतः वेद्यत्वे व्यवहार विषयत्वं न स्यात् इति अनिष्ट प्रसंजनमपि न शक्यते। द्वितीयः अवेद्यत्वानुमानेन अत्र व्यवहार विषयत्वानुमानेन वेदत्वं प्रतिपाद्यते तदपि न संभवति। तस्य प्रतिसाधन निरासमये निराकरिष्यामि। आत्मा वेद्य व्यवहार विषयत्वात् इत्यादिना प्रतिसन्धान तस्य प्रतिसाधन निराकरण प्रतिसाधन सति प्रतिपक्ष अत्र चर्चा न करणीया। यतस्य प्रतिसाधन निराकरण विषये एतादृशस्य आत्मा वेद्या व्यवहार विषयत्वादि एतादृशानि
प्रतिसाधनानि सप्रतिसाधनानि बहूनि उक्तानि तेषां निराकरण प्रसंगे एव मया उच्यते। अतः तस्य निराकरणस्य आवश्यकता नास्ति। तस्मात् अनादिलं स्वप्रकाशलक्ष्यं नादिलं दोषः न विद्यते बिलं दोषः इति अनादिलं स्वप्रकाशलक्षणम्। अतः असमन्ताद् आदिलं दोषः न विद्यते बिलं अनादिलं दोषरहितं स्वप्रकाशलक्षणम् इति। अतः परम प्रमाण विषये सह प्रतिपादयिष्यामि। अतः तो मन्ये समयः अधिकः एव सञ्जातः। यदि अत्र कस्यचित् प्रतिभागिनः काचित् आशंका यद्वा जिज्ञासा पंक्तेः स्फुरणं न सञ्जातम्, अतः जिज्ञासा यदि संभवेत तदा स्फुरणीयः। गुरुजी। हाँ गुरुजी नमस्ते। नमस्ते। का नाम गुरुजी। का नाम है तुम्हारा? श्रुति। श्रुति। कहाँ से आया हो? मैं BHU, मैं बनारस में रहती हूँ गुरुजी, BHU में। अच्छा। हाँ हाँ बोलो। और राजाराम शुक्ला गुरुजी के पास मेरा PhD कर रही हूँ गुरुजी। अच्छा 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 अच्छा। हाँ गुरुजी। हाँ तो बोलिए क्या पूछना? गुरुजी मेरा एक्चुअली ये मेरा बहुत मतलब दिन से मैं ये इसके बारे में सोच रही थी। गुरुजी ये जो अद्वैतीन तो आत्मा सत्यम ज्ञानम अनंतम अथवा सुख स्वरूप नित्यम ज्ञानम सुख स्वरूप ऐसे बोलते हैं। हाँ। और उसके बाद में ये धर्म निर्धर्मक है आत्मा करके जब बोलते हैं कि ये तो मतलब अनित्यत्व अभाव और सुख को बोलते हैं दुख अभाव। तो मतलब मुझे मेरा क्या प्रॉब्लम है कि नैयायिक को तो मोक्ष का स्वरूप बोलते हैं अत्यंत दुखा भाव करके। अगर हाँ तो अद्वैती लोग तो पहले बोलते हैं कि आत्मा तो सुख स्वरूप है, वो तो दुखा भाव से अलग है, सुख एक अलग ही विषय है, मतलब अलग लक्षण है बोलते हैं। तो उसके बाद अगर हम अद्वैती लोग बोलेंगे कि ये सुखा भी जो आत्मा है वो तो मतलब दुखा भाव ही है, तो परमत प्रवेश हो जाएगा ना गुरुजी? ऐसा है, मतलब ये परमत प्रवेश जैसे लग जाएगा। ऐसा है। हाँ। वो देखिए, वो मोक्ष की परिकल्पना के विषय की जो यहाँ पर शंका कर रहे हैं, वहाँ पर एक विंशति जो पदार्थ हैं उनको दुख के रूप में स्वीकार किया गया और उन एक विंशति पदार्थों का अभाव जो है वो मोक्ष है। ठीक है ना? दुखात्मता भाव, उन एक विंशति पदार्थ जो है वही दुख हैं, उनका तंता भाव जो है वो मोक्ष है। यहाँ पर इनकी परिकल्पना है कि आत्मा स्वयं मोक्ष है। कैसा? आत्मा जो है स्वयं शुद्ध बुद्ध मुक्त स्वभाव है। उसमें जो बंध है वो बंध है अविद्या, और अविद्या परिकल्पित प्रपंच जो है वो बंध है। अविद्या परिकल्पित बंध जो परिकल्पित जो जगत है बंध है। आत्मा स्वयं मोक्ष स्वरूप है और आत्मा के स्वरूपावगति हो जाने के बाद अविद्या के सहित सकल प्रपंच की निवृत्ति हो जाती है। वो निवृत्ति अलग पदार्थ नहीं है, वो अभाव जो है अधिकरण स्वरूप होता है। अतः अभाव अधिकरण स्वरूप है हमारे यहाँ।
इसलिए हाँ जी। हमारे यहाँ अभाव को अधिकरण स्वरूप मान लेने पर अलग से धर्म नहीं मानना पड़ता है। उनके यहाँ यदि अभाव को भी मानेंगे तो अभाव भी नैयायिकों के यहाँ अतिरिक्त पदार्थ है, अतः वो भी धर्मत्वेन गृहीत हो जाएगा। अतः हमारे यहाँ विभुत्व को यदि हम अत्यंताभाव, नित्यत्व को अत्यंताभाव के रूप में स्वीकार किया तो वो अत्यंताभाव जो आत्मा में है संसर्ग भाव आदि रूप, वो अतिरिक्त पदार्थ धर्मत्व नहीं होगा, अपितु धर्मी भूत आत्मरूप होगा। अतः कोई आपत्ति नहीं है। उनके यहाँ अभाव को भी मानने पर एक अभाव भी वृत्ति पदार्थ है उनके यहाँ, अतः उनके यहाँ अभाव को मानने पर भी व्यावृत्ति है। अतः ये कथा तो अलग है और भी कभी विस्तृत हमने तो ये था हमको कि ग्रंथ की पंक्तियों में कोई आशंका किसी को हो तब, ये तो चर्चा है। ठीक है, अद्वैत के विषय में चर्चा है, यदि आचार्यों से नहीं पूछेंगे तो कब पूछेंगे। जी, इसीलिए पूछ ली गुरुजी। कहाँ रहती हैं? छात्रावास में? नहीं गुरुजी, मैं अलग अलग रूम लेके रहती हूँ गुरुजी, नरिया के पास रहती हूँ। ठीक है, तो कभी कोई बात नहीं, अभी तो कहीं आने जाने लायक नहीं है। हमारा घर तो जानती होगी, नहीं किसी से पूछेगा तो बता देंगे लोग। जी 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 जी, कोरोना वायरस के बाद जरूर आपसे आपका दर्शन करूंगी गुरुजी। तो हमारा घर जानती हैं? नहीं जानते हैं तो गुरुजी उस दिन आप बताए थे कि हाँ, तो नहीं, वो भी राजा राम भी बता देंगे। नहीं, वहाँ पर संस्कृत विभाग में किसी से पूछेगा तो अभी तो कहीं जाने आने लायक नहीं। अभी पढ़िए, हमारा ये चलता रहेगा। अभी इसके बाद फिर हम अद्वैत सिद्धि चलाएंगे, तो एक ग्रंथ चलता रहेगा, इससे रहो। परंतु कोई चीज जरूर है ना, तो फोन नंबर फोन से भी कभी पूछ सकती हो। पाठ हमारे यहाँ हमेशा चलता रहता है। अभी भी जो है तो इसके बाद शाम को जो है वो क्या कहते हैं भांति चलती है, और क्या कहते हैं न ग्रंथ तो चलता रहता है, तो कभी पढ़ते हैं। हाँ, और किसी को कुछ पूछना है? ठीक है, ठीक है बेटी। जी गुरुजी, धन्यवाद, आपका आशीर्वाद। हेलो हेलो, हाँ राजेश्वर, मुन्नो। हाँ जी भैया, हो गया ना? और किसी को पूछना उछना तो नहीं है? चलिए, ये लड़की ने पूछा, ठीक है, उसकी जिज्ञासा तो उसकी शांत हो गई। चलिए फिर क्या कहते हैं, समाप्त करिए, उनको कहो दो सकते। ठीक है बेटा, सभी गुरुजी, और भी एक छोटा जिज्ञासा थी, वो क्या है कि अब ये जो बोल रहे हैं कि अपरोक्ष व्यवहार योग्यत्व, ये जो इंद्रिय सन्निकर्ष जहाँ जहाँ हो रहा है उधर सब अपरोक्ष व्यवहार योग्यत्व है घटपट में। हाँ जी, पर में ये घट ज्ञान पट ज्ञान ये सभी तो बाद में साक्षी भाष्य ही है ना गुरुजी? ना, ओहो, साक्षी भाष्य हमने उन ज्ञानों को कहा जो ज्ञान इंद्रियादि सन्निकर्ष से जायमान नहीं होते हैं, जो ज्ञान और वो विषय प्रकाशित होते हैं, उसको साक्षी ज्ञान हमने बताया है। घट का तो इंद्रिय सन्निकर्ष जन्य ज्ञान है, घट का अनुमानादि ज्ञान भी है, और अज्ञान है सुक्ति रजत जो प्रातिभाषित पदार्थ है उनका इंद्रिय सन्निकर्ष नहीं है, उनका साक्षी ज्ञान उनके प्रकाशक साक्षी है। वो साक्षी ज्ञान जो है परमात्मक नहीं होता है, ये हमने बताया। घटपटादि ज्ञान तो इंद्रियादि सन्निकर्ष जन्य है, अतः घटपटादि के लिए साक्षी ज्ञान की आवश्यकता है, इन्हें साक्षी प्रकाशता की आवश्यकता है। जी जी, वो ऐसा मतलब शायद ये मेरा कंफ्यूजन होगा
तो मैं सोच रही थी कि यथा शुक्ति मतलब जो ब्रह्म ज्ञान है और जो हमारा मतलब अहम अज्ञान इत्यादि अज्ञान जो है और सुख दुख इच्छादि जो जैसे साक्षी भाष्य है वैसे ही मतलब सर्वम ज्ञानम बाद में तो साक्षी को ही वो नहीं, सर्वम ज्ञानम को नहीं कहा। अच्छा ज्ञाततया वा सर्वम साक्षी भाष्यम कहा। हाँ। जो ज्ञान के विषय हैं, जो ज्ञान के नहीं भी विषय हैं, वो साक्षी भाष्य। ये पंक्ति है विवरण की। ज्ञानों को नहीं कहा कि ज्ञान सभी साक्षी भाष्य हैं। जिन पदार्थों का इंद्रियादि सन्निकर्ष जन्य ज्ञान हो सकता है, उस ज्ञान के विषय विषय वो पदार्थ हैं, उनके लिए केवल साक्षी भाष्यता अपेक्षित नहीं होती है ना। परंतु जिनका इंद्रिय से सन्निकर्ष नहीं है और तद विषय ज्ञान होता है, उनको साक्षी भाष्यता उनकी कही जाती है। और साक्षी भाष्य पदार्थ ज्ञान के विषय